प्रदीप्मां दद्विष्णाद्यपरं सदा वस्यन्त सूरयाः दिवीव चक्षुराशदभिप्रासो विपन्यको जाग्रवाकं दशमिन्दते विष्णाद्यपरमं पदकं पर्यात्य अनन्तराजाभि सर्वस्तोमोदिरात्तमोत्तमभवद्भवति सर्वस्याप्ते सर्वस्य दीप्ते सर्वमेव जयनाप्नोति सर्वं जयते श्रियकान्ताय कल्याणनिधये नतयेत्याम् श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम्। लक्ष्मी समिद्धमालोकसुप्रं विप्रमसच्युषे सच्युषे सर्वलोकानां वेङ्कटेशाय मङ्गलम्। वेदवेदान्तवेद्याय मेघश्यामलमूर्तये पुंसां मोहनरूपाय पुण्यश्लोकाय मङ्गलम्। विश्वामित्रान्तरङ्गाय मिथिलानगरीपते वाग्यानां प्रदीप्मां दद्विष्णाद्यपरं पदकं सदा वस्यन्त सूरयाः दिवीव चक्षुराशदभिप्रासो विपन्यको जाग्रवाकं दशमिन्दते विष्णाद्यपरमं पदकं पर्यात्य अनन्तराजाभि सर्वस्तोमोदिरात्तमोत्तमभवद्भवति सर्वस्याप्ते सर्वस्य दीप्ते सर्वमेव जयनाप्नोति सर्वं जयते श्रियकान्ताय कल्याणनिधये नतयेत्याम् श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम्। लक्ष्मी समिद्धमालोकसुप्रं विप्रमसच्युषे सच्युषे सर्वलोकानां वेङ्कटेशाय मङ्गलम्। वेदवेदान्तवेद्याय मेघश्यामलमूर्तये पुंसां मोहनरूपाय पुण्यश्लोकाय मङ्गलम्। विश्वामित्रान्तरङ्गाय मिथिलानगरीपते वाग्यानां प्रदीप्मां दद्विष्णाद्यपरं पदकं सदा वस्यन्त सूरयाः दिवीव चक्षुराशदभिप्रासो विपन्यको जाग्रवाकं दशमिन्दते विष्णाद्यपरमं पदकं पर्यात्य अनन्तराजाभि सर्वस्तोमोदिरात्तमोत्तमभवद्भवति सर्वस्याप्ते सर्वस्य दीप्ते सर्वमेव जयनाप्नोति सर्वं जयते श्रियकान्ताय कल्याणनिधये नतयेत्याम् श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम्। लक्ष्मी समिद्धमालोकसुप्रं विप्रमसच्युषे सच्युषे सर्वलोकानां वेङ्कटेशाय मङ्गलम्। वेदवेदान्तवेद्याय मेघश्यामलमूर्तये पुंसां मोहनरूपाय पुण्यश्लोकाय मङ्गलम्। विश्वामित्रान्तरङ्गाय मिथिलानगरीपते वाग्यानां प्रदीप्मां दद्विष्णाद्यपरं पदकं सदा वस्यन्त सूरयाः दिवीव चक्षुराशदभिप्रासो विपन्यको जाग्रवाकं दशमिन्दते विष्णाद्यपरमं पदकं पर्यात्य अनन्तराजाभि सर्वस्तोमोदिरात्तमोत्तमभवद्भवति सर्वस्याप्ते सर्वस्य दीप्ते सर्वमेव जय प्रदीप्मां दद्विष्णाद्यपरं पदकं सदा वस्यन्त सूरयाः दिवीव चक्षुराशदभिप्रासो विपन्यको जाग्रवाकं दशमिन्दते विष्णाद्यपरमं पदकं पर्यात्य अनन्तराजाभि सर्वस्तोमोदिरात्तमोत्तमभवद्भवति सर्वस्याप्ते सर्वस्य दीप्ते सर्वमेव जयनाप्नोति सर्वं जयते श्रियकान्ताय कल्याणनिधये नतयेत्याम् श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम्। लक्ष्मी समिद्धमालोकसुप्रं विप्रमसच्युषे सच्युषे सर्वलोकानां वेङ्कटेशाय मङ्गलम्। वेदवेदान्तवेद्याय मेघश्यामलमूर्तये पुंसां मोहनरूपाय पुण्यश्लोकाय मङ्गलम्। विश्वामित्रान्तरङ्गाय मिथिलानगरीपते वाग्यानां प्रदीप्मां दद्विष्णाद्यपरं पदकं सदा वस्यन्त सूरयाः दिवीव चक्षुराशदभिप्रासो विपन्यको जाग्रवाकं दशमिन्दते विष्णाद्यपरमं पदकं पर्यात्य अनन्तराजाभि सर्वस्तोमोदिरात्तमोत्तमभवद्भवति सर्वस्याप्ते सर्वस्य दीप्ते सर्वमेव जयनाप्नोति सर्वं जयते श्रियकान्ताय कल्याणनिधये नतयेत्याम् श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम्। लक्ष्मी समिद्धमालोकसुप्रं विप्रमसच्युषे सच्युषे सर्वलोकानां वेङ्कटेशाय मङ्गलम्। वेदवेदान्तवेद्याय मेघश्यामलमूर्तये पुंसां मोहनरूपाय पुण्यश्लोकाय मङ्गलम्।